Samacana kursa purnamente. नारायण नारायण ओम नमः अहमर्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने रामसलाई महाभाग जी स्वामी पदा। ब्रह्म जिज्ञासा इति पदे जी इति जी पदम समस्तं नव समस्तमेव स्वामी पदा समस्तमेव ब्रह्म ब्रह्मणा जिज्ञासा ब्रह्म जिज्ञासा षष्ठी कर्मणि षष्ठी वर्तते कर्मण षष्ठी अस्ति स्वामी पदा। अत्र अत्र समासे कश्चन क्लेशः नास्ति। केचन आक्षिपन्ति परन्तु यत् उभयो प्राप्ते कर्मणि तत् षष्ठी तत्तु समासस्य निषेधः तु कर्तकर्मणो कृति षष्ठी अस्ति स्वामी पदा। समासे चिंता नास्ति स्वामी पदा। इदानीं चतुर्थी परिग्रहे सप्तमी परिग्रहे और षष्ठी परिग्रहे जी जी कः समासः इति अत्र भेदः ब्रह्मणे जिज्ञासा परंतु ब्रह्मणा जिज्ञासा वा अच्छा हाँ ब्रह्मणा तृतीयादि जिज्ञासा परिग्रहे प्रथमाधिकरणेन समर्थयिष्यमाणयोर्ब्रह्मणो विषयत्व प्रयोजनयोर अन्यतरस्याप्यलाभात् कर्मणि षष्ठी परिग्रहे तदुभयलाभात् कर्मणि षष्ट्यः समासो अयम् इति भावः। कर्मणि षष्ठी समास प्रतिषेध शंका ये समास समर्थने नैव परंतु शंका इयं सम्यक् नास्ति। अत्र यत् उभय प्राप्तौ कर्मणि यदि आचार्यस्य इति स्यात् तदा परन्तु कर्मण्येव षष्ठी तद्य समाधत्ते स्वामी पदाः अद्य समाधयिष्यति। तो तत्र स्मृतिरीत्या अपि अस्य प्रतिषेधशंका निराकृता विदुषां ब्रह्मदर्शनम् इति जी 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 स्मृतवाक्येन और विशिष्य वैयाकरण रीत्या अपि अत्र जिज्ञासा पदम अप्रत्ययाद् इति सूत्रेण जी जी सूत्र विहित आकार रूप कृदन्तम् इति इत्यतोपि नात्र समास प्रतिषेध शंकावकाशः। हाँ जी जी समाधा जिज्ञासा इत्यस्मिन् जी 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 जिज्ञासा एव एवं सूत्रं व्याख्याय अधिकरण शरीर प्रदर्शनार्थं विषयवाक्यम् उदाहरति आदिशब्देन इति। ये अस्माभिः ह्यः अधीतं रात्रिसत्रन्यायः भवता कदाचित् अधिगतं किम्? रात्रिसत्रादिन्यायः मया न अधिगतं रात्रिसत्रादि न्यायः तत्र यो ब्राह्मणः वेदाध्ययनधर्मविचारपूर्वकं धर्मानुष्ठानेन विशुद्धचित्तः कर्मफलभूतात् लोकान् परीक्ष्य धर्मविचारशास्त्राभ्यासतो रात्रिसत्रादिन्यायतः प्रसक्तम् अक्षय्यादिवाक्यानां फलसमर्पकत्वं क्षिपन्त्या ये प्रसक्तम् अक्षय्यादिवाक्यानाम् अक्षय्यं हवै चातुर्मास्य याजिनः सुकृतं भवति इत्यादि वाक्येषु कर्मणः क्षयिष्णुत्वम् अक्षय्यत्वं यत् प्रोक्तं तत्र अर्थवादमात्रम् इति ये स्वीकुर्वन्ति। अच्छा तत्र कृतेन कर्मणा अत्र विषयः सम्बन्धाविद एकाधिकरण्यम् एकसूत्रम् एकाधिकरणम् एकसूत्राधिकरणम् अस्मिन् एकस्मिन्नेव सूत्रे संबंध विषय संबंध विधेय प्रयोजन अधिकारी इत्यादिकम् एकस्मिन्नेव सूत्रे वर्तते। जी जी मम ध्वनि आयाति आयाति स्वामी पद आयाति। परीक्ष्य लोकान् कर्मचितान् ब्राह्मणो निर्मेद माया नास्त्य कृतकृतेन तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत् समितपाणिः श्रोत्रियं ब्रह्मनिष्ठ। अत्र समितपाणि विधानं यत् प्रोक्तम् आसीत् तदद्य मया कस्मिंश्चित् ग्रन्थे अधीतं। समित त्रिसमिधाम् आदाय त्रिसमिधं कृत्वा समित त्रिभिः तत् ये समित विधानं भवति समितपाणिः श्रोत्रियं ब्रह्मनिष्ठ। अन्यत्र सांप्रदायिकेषु तु समितपाणिः नाम मङ्गलद्रव्यं मालाय।
धर्मविचारानन्तरं अच्छा ब्रह्मविचाराय मङ्गलद्रव्यम् आनीय दधि सर्षप दुर्वा क्षतादीनि मङ्गलद्रव्याणि आदाय गच्छेत्। उपायनपाणि अच्छा। समिधस्थः जी जी। उपायनपाणिः। ब्रह्मविचारेण तद्ज्ञानसिद्ध्यर्थं विचाराङ्गं गुरूपसदनं परीक्षलोकान् इत्यादि वाक्यं विधातुं शक्नोति न वा? तदर्थम् इयं भाष्यप्रदर्शिता चिन्ता ब्रह्मविचारार्थं न वा? इदानीम् अग्रे ब्रह्मणः विचार्यत्वविषये सन्देहः। एतावता तु ज्ञातं तत् अत्र भक्तिः तस्य अनन्तरं प्रोक्तम्। अकृत लोकप्रेप्सा रूपं मुमुक्षुत्वं लब्धं। तदनन्तरं भक्तिः यत्र विवेकादिगुणसहकृत परमभक्ति संभावितेन अनेन ब्रह्मापि निर्तिशय निःश्रेयसकरं विचारणीयम् इति ब्रह्मणो जिज्ञासा। ये श्रीकण्ठभाष्यं भवतां पार्श्वे अस्ति न वा? दिवाकर जी वर्तते? अत्रापि प्रश्न संख्या प्रथमाध्यायस्य प्रथमपादस्य प्रथमसूत्रस्य प्रथमसूत्रस्य को वर्तते? पृष्ठसङ्ख्या मम ग्रन्थे तु 86तमः वर्तते। अच्छा। और PDF मध्ये कश्चित् भेदः भविष्यति। जी शान्तदा। तत्र भक्तिविषये सहकृत परमभक्तिसम्भावितेन अनेन यद् भक्तिविषये भक्ति इत्यनेन सम्भावितेन परमभक्तिः तत्कुतस्मात् प्राप्तं तस्य कृते श्वेताश्वतर श्रुतिः प्रस्तूयते शिवार्कमणिदीपिकाकारेण। सापि श्रुति इत्यादि वाक्यं विषय इति भाष्यगतेन अनादिशब्देन ग्राह्या इति सर्वम् अनवद्यं विचारांग संशयं दर्शयति ब्रह्मेति। अयम् इह संशयक्रमः मुमुक्षूणां ब्रह्मविचारोपयोगी इति सूत्रकृता समारभ्यमाणम् इदं शास्त्रं प्रेक्षावत् कर्तृकारकारं भविष्यत्वयोग्यं न वा इति प्रथमं संशयः। तदर्थमियं चिन्ता कृतधर्मविचारस्य धर्मानुष्ठानविशुद्धचित्तस्य धर्मविचाराधिगतम् अक्षय्यादिवाक्यानां यथाश्रुतफलसमर्पकत्वं प्रबलन्यायान्तरेण प्रतिक्षिप्य तत्र अक्षय्यादिवाक्येषु यत् कर्मणां फलम् अक्षय्यं भवति इति प्रतिज्ञापितं तद् अर्धवादमात्रं। तो प्रबलतरं वाक्यं किं? प्रबलन्यायः तद्यथेह कर्मचितो लोकः क्षीयते तथैव अमुत्र। तद्यथेह कर्मचितो लोकः क्षीयते इत्यस्य प्राबल्यम् अधिकं वर्तते। तत्साधनं ब्रह्मज्ञानमिच्छतो अधिकारिणो ब्रह्मविचारेण तद्ज्ञानसिद्ध्यर्थं विचारांगं गुरूपसदनं परीक्ष्य लोकान् इत्यादि वाक्यं विधातुं शक्नोति न वा? द्वितीया शंका। प्रथमा शंका ब्रह्मविचारार्हं न वा? द्वितीया शंका विचारांग गुरूपसदनं नित्यादि वाक्यं विधातुं शक्नोति न वा? तदर्थं परीक्ष्य लोकान् कर्मचितान् ब्राह्मणो निर्वेदमाया नास्त्यकृतः कृतेन। तदनन्तरं तद्विज्ञानार्थं सुगुरुमेवाभिगच्छेत्। द्वाभ्यां वाक्याभ्यां द्विभिः वाक्यम् इति द्विभिर्वाक्यभिः वाक्यम् इत्यस्य द्वितीया किं भवति? जी शान्तदा। वाक्यम् इत्यस्य द्वितीया वाक्यं द्वितीया वाक्य तृतीयायां द्विवचने तृतीया द्विवचने वाक्येन द्विवचने तृतीया द्विवचने वाक्येन वाक्याभ्यां वाक्येभ्यः द्वाभ्यां वाक्ये
हाँ, द्वितीय वाक्याभ्याम, द्वाभ्यां वाक्याभ्यां वाक्याभ्याम। द्वाभ्यां वाक्याभ्यां जी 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 यत् पूर्वं यद् अक्षय्यं अक्षय्यं चातुर्मास्य याजिनः सुकृतं भवति इत्यस्य इत्यस्मात् जी प्राबल्यं सिद्ध्यति। अतएव तत्प्रतिक्षेप्य ततो विरक्तस्य क्षयिष्णुकर्मफलात् विरक्तस्य समाधिसम्पन्नस्य नित्यफलप्रेप्सया तत्साधनं ब्रह्मज्ञानम् इच्छतो अधिकारिणो ब्रह्मविचारेण तद्ज्ञानसिद्ध्यर्थं विचारांगं गुरु उपसदनं परीक्ष्य लोकान् इत्यादि वाक्यं विधातुं शक्नोति न वा इति द्वितीया शंका। तदर्थम् इयं भाष्यदर्शिता चिंता ब्रह्मविचारार्हं न वा इति ब्रह्मविचारार्हं भवति न वा इति संदेहः। विषयो विषयश्चैव अधिकरणे अधिकरणं पंचलक्षणं भवति चतुर्लक्षणं वा? विषयो विषयश्चैव विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरं निर्णय संगतिश्चेति शास्त्रे अधिकरणं स्मृतम्। यतो हि एकसूत्रम् अधिकरणं यद्वा एकाधिकरणं सूत्रम् अतएव अस्मिन्नेव सूत्रे अथातो ब्रह्म जिज्ञासा इत्यस्मिन् सूत्रे पंचानां विषयः अन्यः पूर्वपक्षः उत्तरपक्षः निर्णयः येषां पंचानां समावेशः भवति। एतावता विषयः व्याख्यातम्। इदानीं विषयः संशय एव भवति अन्यत् किमपि वा? संशयः संपूर्वकं विपूर्वकम् अपि शीङ् विषयः इति शयनार्थं धातुः भवति। विषयः मूर्धन्यः शकारः। अच्छा, विषयो विषयश्चैव। इदानीं विषयः व्याख्यातं। विषयः भवति ब्रह्मविचारार्हं भवति न वा इति संदेहः। विषयः संदेहः। इदानीं पूर्वपक्षस्तु ब्रह्मविचारयोग्यं न भवति। तत्र संदेहाभावात् न कोऽपि ब्रह्मणः सद्भावविषये संदेहानः। कथं संदेहाभावः? अयमात्मा ब्रह्मेति श्रुति अयमिति प्रत्ययेन प्रत्यक्षसिद्धमेवात्मानं ब्रह्म इत्युपदिशति। ततः कुतोऽत्र संदेहकलङ्कप्रसङ्गः? किंच विचारस्य उत्तरपक्षी पूर्वपक्षः उत्तरपक्षः किंच विचारस्य फलं हि तद्विषयज्ञानं ज्ञानं च ज्ञेयपरिच्छेदः वेदान्तविचारजन्यं ज्ञानं ब्रह्म परिच्छिन्नति न वा? यदि परिच्छिन्नति तदा तस्य परिच्छेदातीतत्वभङ्गप्रसङ्गः। यदि न परिच्छिन्नति ब्रह्म तदा यथावत् न प्रकाशेत। अयमिति हि परिच्छिन्नो घटो अवगम्यते ततो ब्रह्म विषयं ज्ञानम् अपि न संभवति। तथापि प्रयोजनं च उत्तरपक्षः तथापि प्रयोजनं च न किंचित् पश्यामः न मुक्तिः प्रयोजनम्। अनादिसिद्ध संसारस्य दुरपहनवत्वादित्येवं प्राप्ते ब्रूमः सर्वदा समारम्भणीयं शास्त्रम्। एतावता प्रयोजनम् इति संशयः विषयः एकैव भवति। विषयो विषयश्चैव पूर्वपक्षः विषयः पूर्वपक्षः उत्तरपक्षः